नमस्सर्वेभ्यः सुस्सायं च। अद्य मीमांसादर्शने विधिविमर्शं कुर्मः। विधिः चतुर्विधः। उत्पत्तिविधिः, विनियोगविधिः, अधिकारविधिः, प्रयोगविधिः च। तत्र उत्पत्तिविधिः कर्मस्वरूपमात्रबोधकः भवति। यथा अग्निहोत्रं जुहोति। विनियोगविधिः अङ्गप्रधानसम्बन्धबोधकः भवति। अधिकारविधिः कर्मजन्यफलस्वाम्यबोधकः भवति। यथा यजेत स्वर्गकामः। प्रयोगविधिः अङ्गानां क्रमबोधकः भवति। तत्र विनियोगविधिः प्रयोगविधिः च इतोपि वक्तव्यमस्ति। विनियोगविधि मध्ये 6 प्रमाणानि सन्ति। श्रुतिः, लिङ्गं, वाक्यं, प्रकरणं, स्थानं, समाख्या चेति। श्रुतिः अर्थात् निरपेक्षवः रवः। त्रिविधः: विधात्री, अभिधात्री, विनियोक्त्री चेति। विधात्री नाम लिङ्गाद्यात्मिका। अभिधात्री नाम व्रीह्यादिश्रुतिः। विनियोक्त्री नाम यस्य शब्दस्य श्रवणादेव सम्बन्धः प्रतीयते। विनियोक्त्री पुनः त्रिविधः: विभक्तिरूपा, एकाभिधानरूपा, एकपदरूपा चेति। विभक्तिरूपा यथा व्रीहिभिः यजेत। अत्र व्रीहिभिः, व्रीह्या, व्रीहिभ्यां, व्रीहिभिः तृतीया विभक्ति अस्ति, अतः विभक्तिरूपा। व्रीहीन् प्रोक्षति। अत्र व्रीहिं, व्रीह्यौ, व्रीहि इति द्वितीया विभक्तिः अस्ति, विभक्तिरूपा। यदाहवनीये जुहोति। आहवनीये रामे कृष्णे सप्तमी विभक्ति। एवं विभक्तिरूपा विनियोक्त्री विधेः उदाहरणानि सन्ति। व्रीहिभिः यजेत, व्रीहीन् प्रोक्षति, यदाहवनीये जुहोति इत्यादयः। एकाभिधानरूपा विनियोक्त्री विधिः। उदाहरणं पशुना यजेत। अत्र एकत्व पुंस्त्वयोः समानाभिधानश्रुत्या कारकाङ्गत्वम्। एकपदरूपा विनियोक्त्री विनियोगविधिः। उदाहरणं तत्र एकपदरूपा विनियोक्तृविधिः इत्युक्ते एकपदश्रुत्या यागाङ्गत्वं। कर्तृपरिच्छेदद्वारा अमूर्तायाः एकपदश्रुत्यायाः भावनाङ्गत्वं। कर्ता आक्षेपलभ्यः। कर्ता। अनन्तरं तत्र प्रमाणद्वयं द्वितीयप्रमाणं वर्तते लिङ्गम्। अर्थात् शब्दसामर्थ्यं, शब्दरूढिः वा। यथा बहिर्देवसदनं दामीति। यौगिकशब्दसमाख्यातो
रूढ्यात्मकलिङ्गशब्दस्य भिन्नत्वात्। तृतीयप्रमाणमस्ति वाक्यं समभिव्याहारः। शेषशेषिवाचकपदयोः सहोच्चारणं भवति वाक्यं। यथा यस्य पर्णमयी जुहुर्भवति न स पापं श्लोकं शृणोति। अत्र पर्णदाजुह्वोः समभिव्याहारादेव पर्णतया जुह्वङ्गत्वम्। चतुर्थप्रमाणमस्ति प्रकरणम् उभयाकाङ्क्षा इत्यर्थः। किं भावयेत्, उपकार्याकाङ्क्षा भावयेत्। कथं भावयेत्, उपकाराकाङ्क्षा। किं भावयेत् इत्येव उपकार्याकाङ्क्षा इत्युक्ते किं भावयेत् इति आकाङ्क्षा। उपकारकाकाङ्क्षा इत्युक्ते कथं भावयेत् इति आकाङ्क्षा। अर्थात् किं भावयेत् इत्यस्य अर्थः, प्रश्नस्य उत्तरमेव उपकार्यं भवति। कथं भावयेत् इति प्रश्नस्य उत्तरमेव उपकारकं भवति। तद् प्रकरणं द्विविधं भवति। महाप्रकरणम् अवान्तरप्रकरणं चेति। महाप्रकरणं मुख्यभावनासम्बन्धिप्रकरणं भवति। अवान्तरप्रकरणम् अङ्गभावनासम्बन्धिप्रकरणमस्ति। महाप्रकरणं प्रयाजादीनां दर्शपूर्णमासाङ्गत्वं भवति। अवान्तरप्रकरणम् अभिक्रमणादीनां प्रयाजाद्यङ्गत्वं भवति। अनन्तरं पञ्चमप्रमाणं स्थानम् अर्थात् देशसामान्यं। स्थानमपि द्विविधं भवति। पाठसादेश्यम् अनुष्ठानसादेश्यं चेति। पाठसादेश्यं पुनः द्विविधं भवति। यथासङ्ख्यपाठः सन्निधिपाठः चेति। अनुष्ठानसादेश्यम् इत्युक्ते पशुधर्माणाम् अग्निशोमीयार्थत्वं भवति अनुष्ठानसादेश्यम्। अनन्तरम् अन्तिमप्रमाणं विनियोगविधौ अन्तिमप्रमाणमस्ति समाख्या। षष्ठप्रमाणम्। समाख्या इत्युक्ते यौगिकः शब्दः द्विविधः भवति। वैदिकी लौकिकी चेति समाख्या द्विविधा भवति। वैदिकी इत्यस्य उदाहरणमस्ति होतृचमस। लौकिकी समाख्या अस्ति आध्वर्यवम्। अनन्तरं प्रयोगविधिः। विधिः चत्वारः: उत्पत्तिविधिः, विनियोगविधिः, अधिकारविधिः, प्रयोगविधिः। इदानीं प्रयोगविधेः विषये पठामः। प्रयोगविधिः नाम अङ्गानां क्रमबोधकः विधिः। अत्रापि षट् प्रमाणानि सन्ति। श्रुतिः, अर्थक्रमः, पाठक्रमः, स्थानं, मुख्यक्रमः, प्रवृत्तिक्रमः चेति षट् प्रमाणानि। आदौ श्रुतिः। श्रुतिः नाम क्रमपरवचनं। तद् द्विविधं भवति। केवलक्रमपरं, तद् विशिष्टपदार्थपरं चेति। केवलक्रमपरम् इत्यस्य उदाहरणमस्ति वेदं कृत्वा वेदिं करोति। तद् विशिष्टपदार्थपरं श्रुतेः उदाहरणमस्ति वषट्कर्तुं
कर्तुः प्रथमभक्ष इति। श्रुतिः इतरप्रमाणापेक्षया बलवती। श्रुतीनां वचनकल्पनाद्वारा क्रमप्रमाणत्वात्। द्वितीयप्रमाणमस्ति अर्थक्रमः, अर्थात् प्रयोजनवशेन क्रमनिर्णयः। यथा अग्निहोत्रं जुहोति यवागुं पचति। अत्र हि यवाग्वा होमार्थत्वेन तत्पाकः प्रयोजनवशेन पूर्वमनुष्ठीयते। अर्थक्रमः पाठक्रमात् बलवान् अस्ति। श्रुतिः सर्वेभ्यः प्रमाणेभ्यः बलवती अस्ति। अर्थक्रमः द्वितीय भवति। अर्थक्रमः पाठक्रमात् बलवान् अस्ति। तृतीयप्रमाणं भवति पाठक्रमः, अर्थात् पदार्थबोधकवाक्यानां क्रमः। पाठक्रमः द्विविधः, मन्त्रपाठः, ब्राह्मणपाठः चेति। तत्र मन्त्रपाठः इत्यस्य उदाहरणमस्ति आग्नेयाग्नेशोमीययोः तत्तत् याज्यानुवाक्यानां पाठाद्यः क्रमः। ब्राह्मणपाठः यथा समिधो यजति तनूनपातं यजति समिधो यजति तनूनपातं यजति। क्रमस्मारकत्वेन स्वीक्रियन्ते बलीः। अत्र ब्राह्मणपाठः क्रमस्मारकत्वेन स्वीक्रियन्ते। मन्त्रपाठः ब्राह्मणपाठात् बलीयान्। अनन्तरं चतुर्थप्रमाणमस्ति स्थानम्, अर्थात् उपस्थितिः। तत्र विनियोगविधिमध्ये स्थानमिति प्रमाणस्य अर्थं भवति देशसामान्यं। प्रयोगविधिमध्ये स्थानमित्यस्य अर्थः भवति उपस्थितिः। एवमेव विनियोगविधिमध्ये श्रुतिः इत्यस्य अर्थः अस्ति निरपेक्षः रवः। प्रयोगविधिमध्ये श्रुतिः इत्यस्य अर्थः भवति क्रमपरवचनम्। इदानीं स्थानमित्यस्य अर्थः भवति उपस्थितिः। चतुर्थप्रमाणम् साध्यस्क्रे सोमयागविशेषे। सोमयागविशेषस्य नाम भवति साध्यस्क्रम्। साध्यस्क्रे अग्निशोमीयसवनीयानुबन्ध्यानां सवनीयदेशे सहानुष्ठाने कर्तव्ये आदौ सवनीयपशोरनुष्ठानम् इतरयोः पश्चात् तस्मिन् देशे आश्विन्ग्रहणानन्तरं सवनीयस्यैव प्रथमम् उपस्थितिः। पुनरेकवारं वदामि। साध्यस्क्रे सोमयागविशेषे अग्निशोमीयसवनीयानुबन्ध्यानां सवनीयदेशे सह अनुष्ठाने कर्तव्ये आदौ सवनीयपशोरनुष्ठानम् इतरयोः पश्चात् तस्मिन् देशे आश्विन्ग्रहणानन्तरं
सवनीयस्यैव प्रथमम् उपस्थितिः। इदानीं पञ्चमप्रमाणमस्ति मुख्यक्रमः, अर्थात् प्रधानक्रमेण यः अङ्गानां क्रमः। प्रधानक्रमः अङ्गक्रमे हेतुः कारणम्। प्रयाजशेषेण आदौ आग्नेयहविषोऽभिधारणं, पश्चात् ऐन्द्रस्य दध्नः, आग्नेय ऐन्द्रयागयोः पौर्वापर्यात् द्वयोरभिधारणयोः स्वस्वप्रधानेन तुल्यम्। एकान्तरितं व्यवधानात् व्युत्क्रमेणाधारे आग्नेय हविरभिधारणाग्नेय यागयोः अत्यन्तम् अव्यवधानम्। ऐन्द्रदध्यभिधारण इन्द्रयागयोः द्वयन्तरितं व्यवधानम्। व्युत्क्रमेणाधारे आग्नेय हविरभिधारण आग्नेययागयोः अत्यन्तम् अव्यवधानम्। ऐन्द्रदत्यभिधारण ऐन्द्रयागयोः द्वयन्तरितं व्यवधानम्। इदानीं षष्ठप्रमाणम्, अन्तिमप्रमाणमस्ति प्रयोगविधौ प्रवृत्तिक्रमः। द्वितीयादिपदार्थानां प्रथमानुष्ठितपदार्थक्रमात् यः क्रमः यथा, यः क्रमः तद् सः प्रवृत्तिक्रमः भवति। द्वितीयादिपदार्थानां प्रथमानुष्ठितपदार्थक्रमात् यः क्रमः सः प्रवृत्तिक्रमः भवति। यथा प्राजापत्यपश्वङ्गेषु प्रजापत्यपशूनां सम्प्रतिपन्नदेवताकत्वेन युगपत् अनुष्ठानात् उपपद्यते इति। एवं विधिविमर्शः अपि समाप्तः, मीमांसादर्शनमपि समाप्तम्। धन्यवादः।